मुखसैकदन्तश्च कपिलोकतकर्णकः लम्बोदरसवितो विघ्नाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गणैकः सङ्ग्रामे सङ्कटे चैव विघ्नस्य न जायते शुक्लं वरदं देवं सजीवनं सुभुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अग्निसुता सिद्ध्यर्थं भूयतो यासुरासुरे सर्वविघ्नहरस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वासाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते सर्वदा सर्वकार्येषु नास्ते काममङ्गलं येषां हृदि भगवान् मङ्गलाय तन्महि तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते तेन्द्रियोगं स्मरामि लाभस्यतां जयस्यतां कुतस्यतां अपराध्य येषां हिन्दीवरश्यामो हितसोदराजनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयभूतिर्ध्रुवाणि त्रिमति मम अन्यासङ्गेन्दो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं माम्यहं स्मृते सकलकल्याणं भारतं यत्र जायते पुरुषं तं जं नित्यं व्रजामि शरणं हरिं सर्वेष्वारम्भकारेषु श्रीभुवनेश्वरा देवादिसन्तुनश्रुतिं प्रणवेशाजना विश्वेशं माधवं नृण्णिं दण्डपाणिं च वैभवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकर्णिकां विनायकं गुरुं भानुं नमाविष्णुमहेश्वरां सरस्वतीं प्रणम्यादो सर्वकार्यसिद्धये वक्रतुण्ड महाकाय कोटिसूर्य समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सर्वाभ्यो देवेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः ध्यायामि समर्पयामि हरि ओम ओम श्रीमन्महागणाधिपतये नमः।